शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमद आनन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः शकलः संमितामितः कूष्माण्डगणसम्भूतर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनेशश्च भूतानाम् पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणः कविः कवीनामृषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलोपूषदन्तभित् उमाङ्गकेळी कुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदृश्यश्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिर्ध्वजी देवदेवस्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्रजिनाम्बरा इच्छाशक्तिधरो देवत्राता दैत्यविमर्धना शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्य भोः शम्भुतेजः शिवाशोकहरी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्थुनी भवः यज्ञकायो महीनादो गिरिवर्षशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुच्छ्रुतिः ब्रह्माण्डकुम्भचिद्व्योमफालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरथो धर्मो धर्मिष्ठो नाम बृंहितः ग्रहर्षदशवो वाणी जिह्वो वासवनासिकः कुलाचलाम्पः सोमार्कघण्टो रुद्रशिरोधरः नदेनदभुजः सर्पाङ्गुलिको तारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रूदग्रजानुकः। पातालजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः। ज्योतिर्मण्डलम् लाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशायी वियत्केळिसरोरुहः। सद्भक्तध्याननिगलो पूजावारिनिवारितः। प्रतापे काश्यपसुतो गणपो विटपीबली। यशस्वी धार्मिकस्वोजाः प्रमथः प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्रशिरोधृतपदर्ज्वालिनी मौळिलालितः। नन्दानन्दितपीठश्रीर्भोगदा भूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नः सूत्या नित्यवतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः। विपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णकः। पीनजङ्घाशिष्ठजानुस्थूलरूपोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिर्पीनवक्षार्बृहद्भुजः। पीनस्कन्धो कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गदक्षदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूरकर्णो निबिडमस्तकः। स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रेवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरः शार्ङ्गी बीजापूरगदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशोधृतोत्पलः शाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लिधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधूतारिसमोहकः। मातुलुङ्गधरो चूतकलिकाभृत्कुठारवान्। पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराह वामाङ्गरतिकन्दर्पपश्चिमः। आमोदमोदजननः स्वप्रमोदप्रमोदनः। समेधितसमृद्धश्रीर्बुद्धिः सिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः। विघ्नसम्पल्लतोपघ्नो नदोन्निद्रमदद्रवः। विघ्नकृन्विघ्नचरणो द्राविणी शक्तिसत्कृतः। तीव्रप्रसन्ननयनो ज्वालिनी पालनैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुधारामनो मोदमहाशङ्खनिधिप्रभुः। नमद्वसुमती मौळि महापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवान्। ऐरावतादि सर्वाशा वारणा वरुणप्रियः। वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः। जयो जयपरीवारो विजयो विजयावहः। अजितार्जितपादाब्जो नित्या नित्यावतंसितः। विलासिनीकृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगासंश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः कामो मानवी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नളിनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्बीस्तुङ्गसशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मधुघास्थिरलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सर्वकालिकसंसिद्धिर्नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयोऽन्तरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योऽक्षयो जय्यो अनाथश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः। अनाकारोऽभिभूम्यग्निबलघ्नो व्यर्थतिक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुवाहनकेत्वाशापूरकाखुमहारणः। इक्षुसागरमध्यस्थो इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानः श्रीरिन्द्रनीलसमुद्युतीः। इन्दीवरदलश्यामो इन्दुमण्डलदर्शनः। इन्द्रप्रिय इडाभाग इडाधाम्नेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईशघः। ईषणत्रयकल्पान्त ईहमात्रविवर्जितः। उपेन्द्र उडुपन्मौलिरुडेरकबलिप्रियः। उन्नतावन उत्तुङ्ग उदरस्त्रिदलाग्रणीः। ऊर्जस्वामज्ज्वलतमो ऊहापोह दुरापधः। ऋग्यजुः साम सम्भूतिबुद्धिः सिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः। स्वभक्तविघ्ननाशश्च मरद्विच्छक्तिलोपकृत्। विमुखार्चानाविलुप्तः श्रीलूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेजिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः। ऐरम् मदनमोन्मेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्य विग्रहः। सुरनागानामङ्कुशश्च सुरविद्विषमङ्कुशः। असिमस्तविनर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पो कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथको कटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खतान्तस्थः खनिर्मलः। कर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुहागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरुर्गुरुः। घण्टा घर्घरिकामाली घण्टकुम्भो घटोदरः। चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्षो छन्दविग्रहः। जगद्यो निर्जगत्साक्षि जगदीशो जगन्मयः। जपो जपवरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसद्दान झङ्कारि भ्रमराकुलः। टङ्कारस्फारसंवर्या वामकारिमणिनूपुरः। तापत्रयनिवारी च सर्वमन्त्रैकसिद्धिदः। दुण्डिमुण्डो डाकिनीलो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः। तत्त्वानाम् परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरो जङ्गमो जगत्। दक्षयज्ञप्रथमनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमलो दैत्यवारणवारणः। दंष्ट्रालग्नद्विपघटो देवार्थम् मृगजाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो पदमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परम् व्योम परम् धाम परमात्मा परम् पदः। परात्परः पशुपतिः पूर्णमोदकसारवान्। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः। फलहस्तो फणिपतिः फेत्कारफणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेळीकुतूहली। ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मविप्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावणिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलवान्मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षा रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबान्धव विष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्मशमप्राप्तो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारो षडक्षरः। संसारवैद्यः सर्वज्ञो सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनो स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनो हव्यकव्यभुक्। हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपोक्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणीसुरद्रुमः। धर्मप्रद्रोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूपकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषघ्नो पुत्रपौत्रदः। मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः। प्रहरश्च दिवानक्तो अहोरात्रो अहर्निशः। पक्षो मासायनो वर्षायुगः कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करण अंशकः। लग्नो होराकालचक्रो मेरुः सप्तर्षयध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शनीरविः। कालसृष्टिस्थितिर्विश्वस्थावरो जङ्गमो जगत्। घोरापोऽग्निर्मरुद्व्योमाहङ्कृते प्रकृतिः पुमान्। ब्रह्म विष्णुः शिवो रुद्ररीशशक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षो रक्षाश्च किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरिताः शैला भूतो भव्यो भवोद्भवः। साङ्ख्यो पातञ्जलो योगः पुराणश्च श्रुतिस्मृतिः वेदाङ्गाश्च सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः वैखानसो भागवतो मानुषो पाञ्चरात्रकः शैवः पाशुपतः कालमुखो भैरवशासनः शाक्तो वैनायकः सौरो जैनभूर्झकसंहितः सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः बन्धो मोक्षः सुखो भोगो योगः सत्य अणुर्महात् स्वस्ति हुं रूप षड्रूप खड्गभ्रूश्च स्वधामयः स्वाहारूपः षड्रूपो वो षड्रूपो वषण्मयः ज्ञानविज्ञान आनन्दो बोधः संविच्छमो यमः एको एकाक्षरो एक एकाक्षरपरायणः एकाग्रधोरेकवीरो एकानेकस्वरूपधृत् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः त्रैमातुरद्विपदनो द्वन्द्वातीतद्वयातिगः त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादित्रिशक्तीशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायकरो चतुर्विधफलप्रदः चतुराननसम्प्रीतश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतो चतुर्थीतिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरो पञ्चप्रणवभाविकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिछेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडोर्मिभयभञ्जनः षट्तर्कदूरः षट्कर्मनिरतः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डितः सप्तस्वर्लोकमकुटः सप्तः सप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तछन्दोनिधिः सप्तहोताः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छदामोदमदः सप्तछन्दो मुखप्रियः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणः अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजाननः अष्टशक्तिसमृद्धः श्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः अष्टभैरवसंसेव्य अष्टवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागाननाध्यासी नवनिध्यनुशासिता नवद्वारघनाधारो नवधारनिकेतनः नरनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथ महानाथो नवनागविभूषणः नवरत्नविचित्राङ्ग नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिरुद्रैः संस्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डद्वादशाङ्कनिकेतनः त्रयोदशभिदाखिन्न विश्वे देवाधिदैवतः चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः साम पञ्चदशो पञ्चदशी शीतांशु निर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः सप्तसप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिस्रष्टा अष्टादशमुनिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत्। 32 भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। 36 तत्त्वसम्भूतिरष्टत्रिंशत्कशातनुः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। 50 श्रेणिः 50 रुद्रविग्रहः। 50 विष्णुशक्तीशः 50 मातृकालयः। 52 वपुःश्रेणिस्त्रिषष्ट्यक्षरसंश्रयः। 64 निर्णेता 64 कलानिधिः। 64 महासिद्धयोगिनी वृन्दवन्दितः। 68 महातीर्थक्षेत्रभैरवभावनः। 94 मन्त्रात्मा 96 प्रभुः। शतानन्दः शतमखः शतपत्रायते क्षणः। शतानीकः शतधृतः शतधारवरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलावहः। फणमण्डलसाहस्रफणिराजकृतासनः। 10 सहस्रफणाभृत्फणिराजकृतासनः। 88 सहस्रौघमहर्षिस्तोत्रयन्त्रितः। महाकायो महात्मापि चण्डिलश्चेष्टदोरसः। आधारोऽसौ वेदमयो हेरम्बस्कन्दपूर्वजः। लक्षाधीशप्रियाधारो लक्षारमनोमयः। 4 लक्षजपः प्रीतश्चतुर्लक्षप्रकाशितः। 84 लक्ष्याणाम् जीवानाम् देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः। कोटियज्ञप्रमथवः कोटियज्ञफलप्रदः। शिवा भवाद्यष्टकोटिविनायकधुरन्धरः। 7 कोटिमहामन्त्रमन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवता सेव्यरनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः।